एकात्मता स्तोत्रम्। ॐ सच्चिदानन्दरूपाय नमोऽस्तु परमात्मने, ज्योतिर्मयस्वरूपाय विश्वमाङ्गल्यमूर्तये। प्रकृतिः पञ्चभूतानि ग्रहलोकास्वरास्तथा दिशः कालश्च सर्वेषां सदा कुर्वन्तु मङ्गलम्। रत्नाकराधौतपदां हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरम्। महेन्द्रो मलयः सह्यो देवतात्मा हिमालयः, ध्येयो रैवतको विन्ध्यो गिरिश्च रावलिस्तथा। गंगा सरस्वती सिन्धुर्ब्रह्मपुत्रश्च गण्डकी कावेरी यमुना रेवा कृष्णा गोदा महानदी। अयोध्या मधुरा माया काशी काञ्ची ह्यवन्तिका, वैशाली द्वारिका ध्येया पुरी तक्षशिला गया। प्रयागः पाटलीपुत्रं विजयानगरं महत्, इन्द्रप्रस्थं सोमनाथः तथामृतसरप्रियं। चतुर्वेदाः पुराणानि सर्वोपनिषदस्तथा, रामायणं भारतं च गीता सद्दर्शनानि च। जैनागमास्त्रिपिटकाः गुरुग्रन्थः सतां गिरः, एष ज्ञाननिधिश्रेष्ठः श्रद्धेयो हृदि सर्वदा। अरुन्धत्यनसूया च सावित्री जानकी सती, द्रौपदी कण्णगी गार्गी मीरा दुर्गावती तथा। लक्ष्मीरहल्या चेन्नम्मा रुद्रमाम्बा सुविक्रमाः, निवेदिता शारदा च प्रणम्या मातृदेवताः। श्रीरामो भरतकृष्णो भीष्मो धर्मस्तदार्जुनः, मार्कण्डेयो हरिश्चन्द्रः प्रह्लादो नारदो ध्रुवः। हनुमान् जनको व्यासो वसिष्ठश्च सुको बलिः, दधीचि विश्वकर्माणौ पृथुवाल्मीकिभार्गवाः। भगीरथश्चैकलव्यो मनुर्धन्वन्तरिस्तथा, शिबिश्चरन्ति देवश्च पुराणोद्गीतकीर्तयः। बुद्धाजिनेन्द्र गोरक्षः पाणिनिश्च पतञ्जलिः, शङ्करो मध्वनिम्बार्कौ श्रीरामानुजवल्लभौ। झूले लालोथ चैतन्यः तिरुवल्लुवरस्तथा, नायन्मारालवाराश्च कम्बश्च बसवेश्वरः। देवलो रविदासश्च कबीरो गुरुनानकः, नरसिंहतुलसीदासो दशमेशो दृढव्रतः। श्रीमत्शङ्करदेवश्च बन्धुसायणमाधवौ, ज्ञानेश्वरस्तुकारामो रामदासः पुरन्दरः। विरसा सहजानन्दो रामानन्दस्तथा महान्, वितरन्तु सदैवैते दैवीं सद्गुणसम्पदं। भरतर्षिः कालिदासः श्रीभोजो जगणस्तथा, सूरादासस्त्यागराजो रसखानस्य सत्कविः। रविवर्मा भातखण्डे भाग्यचन्द्रस्य भूपतिः, कलावन्तश्च विख्याताः स्मरणीया निरन्तरम्। अगस्त्यः कम्बुकौण्डिन्यो राजेन्द्रश्चोलवंशजः, अशोकः पुष्यमित्रश्च खारवेलः सुनीतिमान्। चाणक्यचन्द्रगुप्तौ च विक्रमः शालिवाहनः, समुद्रगुप्तः श्रीहर्षः शैलेन्द्रो बप्परावलः। लाजिद्भास्करवर्मा च यशोधर्मा च हूणजित्, श्रीकृष्णदेवरायश्च ललितादित्य उद्बलः। मुसुनूरी नायकौतो प्रतापः सौ भूपतिः, रणजित्सिंह इत्येते वीरा विख्यातविक्रमाः। वैज्ञानिकाश्च कपिलः कणादसुश्रुतस्तथा, चरको भास्कराचार्यो वराहमिहिरः। नागार्जुनो भरद्वाजः आर्यभट्टो बसुर्बुधः, ध्येयो वेङ्कटरामश्च विज्ञारामानुजादयः। रामकृष्णो दयानन्दो रवीन्द्रो राममोहनः, रामतीर्थो रविन्दश्च विवेकानन्द उद्यसाः। दादाबाई गोपबन्धु तिलको गान्धिराधृताः, रमणौ मालवीयश्च श्रीसुब्रह्मण्य भारती। सुभाषप्रणवानन्दः क्रान्तिवीरो विनायकः, ठक्करो भीमरावश्च
పులే నారాయణో గురు సంగశక్తి ప్రణేతారో కేశవో మాధవస్తథా స్మరణీయాస్తదైవైతే నవచైతన్యదాయకాः అనుక్తాయే భక్తా ప్రభుచరణ సంసక్త హృదయాः అనిర్దిష్టా వీరా అది సమర ముద్దస్వర రిపవः సమాజోదత్తారः సుహితకర విజ్ఞాన నిపుణాः నమస్తేభ్యో భూయాత్ సకల సుజనేభ్య ప్రతిదినం ఇదమేకాత్మతా స్తోత్రం శ్రద్ధయా యः సదా పఠేత్